मौनव्याख्यप्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्टान्ते वसदृष्टिं गणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्वा रामं मुदितवदनं दक्षिणामूर्तिमीडे विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायाया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयश्चेच्छया तस्मै श्रीगुरुमूर्तये नमम्यिदं श्रीदक्षिणामूर्तये यस्तैव स्फुरणं सदात्मकं मसत्कल्पार्धकं भासते साक्षात् तत्त्वमसीति वदवचसा यो बोधयत्राश्रितान् यत्साक्षात्कारणात् भवेन् पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नानाचिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानयस्य तु चुक्षरादिकरणद्वारा बहिः संदते जानामीति तमेव बान्धमनुबाध्ये तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रयण्यापि चलां बुद्धिं च शून्यं विदु त्रिबालाण्डजडोपमास्त्यः मितिभ्रान्ता भृशं वादिना मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रकरुणोपसंहरणतो यो भूत्सुषुप्तपुमान् जागृत्यप्नमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्यादिष्यपि जाग्रदादिषु तदा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमिहमित्यन्तस्फुरन्तं सदा स्मात्मानं प्रकटीकरोति भजतां यो भद्रया मुद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धता शिष्याचार्यतया तदैव पितृपुत्राद्यात्मना भेदते स्वप्ने जाग्रति वायु एष पुरुषो माया परिभ्रामिता तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये घोरं भास्यनलो नीलोऽम्बरमहर्नादो हिमांशुपुमा नित्या भाति चराचरात्मकमिदं यस्त्वैव मूर्त्याष्टकम् नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्माद् विभो
तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थ मनन्नाद्यानाञ्च संकीर्तनात्। सर्वात्मत्वमहाविभूतिसहितं स्वाद्वीश्वरत्वं स्वत्वसिद्धतेत्। तत्पुनरष्टदा परिणतं चैश्वर्यमव्याहतं वटविटपि समीपे भूमिभागे निषण्णम्। सकलमुनिजननां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं श्रीदक्षिणामूर्तिदेवं। जननमरणदुःखच्छेद दक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा। गुरोस्तु मौनं व्याख्यानां शिष्यास्तु छिन्न संशया। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः। मौनव्याख्यप्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्टान्ते वसदृष्टिं गणैरावृतं ब्रह्मनिष्ठैः। आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्वा रामं मुदितवदनं दक्षिणामूर्तिमीडे। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायाया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम्। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्रचित्रीकृतम्। मायावीव विजृम्भयत्यपि महायोगी वयश्चेच्छया। तस्मै श्रीगुरुमूर्तये नमम्यिदं श्रीदक्षिणामूर्तये। यस्तैव स्फुरणं सदात्मकं मसत्कल्पार्धकं भासते साक्षात् तत्त्वमसीति वदवचसा यो बोधयत्राश्रितान्। यत्साक्षात्कारणात् भवेन् पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाचिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानयस्य तु चुक्षरादिकरणद्वारा बहिः संदते। जानामीति तमेव बान्थ मनुबात्ये तत्समस्तं जगत्। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रयण्यापि चलां बुद्धिं च शून्यं विदु। त्रिबालाण्डजडोपमास्त्यः मिति भ्रान्ता भृशं वादिना। मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे। तस्मै श्रीगुरुमूर्तये
नम इदं श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रकरुणोपसंहरणतो यो भूत्सुषुप्तपुमान् जागृत्यप्नमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्यपि जाग्रदादिषु तदा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमिहमित्यन्तस्फुरन्तं सदा स्मात्मानं प्रकटीकरोति भजतां यो भद्रया मुद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धता शिष्याचार्यतया तदैव पितृपुत्राद्यात्मना भेदते। स्वप्ने जाग्रति वायु एष पुरुषो माया परिभ्रामिता तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरं भास्यनलो नीलोऽम्बरमहर्नादो हिमांशु पुमा नित्या भाति चराचरात्मकमिदं यस्त्वैव मूर्त्याष्टकम्। नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थ मनन्नाद्यानाञ्च संकीर्तनात्। सर्वात्मत्वमहाविभूतिसहितं स्वाद्वीश्वरत्वं स्वत्वसिद्धतेत् तत्पुनरष्टदा परिणतं चैश्वर्यमव्याहतं वटविटपि समीपे भूमिभागे निषण्णम्। सकलमुनिजननां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं श्रीदक्षिणामूर्तिदेवं। जननमरणदुःखच्छेद दक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा। गुरोस्तु मौनं व्याख्यानां शिष्यास्तु छिन्न संशया। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः। दक्षिणामूर्तये नमः।